श्री शरभेश्वर अष्टकस्तोत्र देवादिदेवाय जगन्मयाय शिवाय नालीकनिभाननाय शर्वाय भीमाय शराधिपाय नमोऽस्तु तुभ्यं शरभेश्वराय हराय भीमाय हरिप्रियाय भवाय शान्ताय परात्पराय मृडाय रुद्राय विलोचनाय नमोऽस्तु तुभ्यं शरभेश्वराय शितांशुचूडाय दिगम्बराय सृष्टिस्थितिध्वंसकारणाय जटाकलापाय जितेन्द्रियाय नमोऽस्तुभ्यं शरभेश्वराय कलङ्ककण्ठाय भवान्तकाय कपालशूलोत्तकराम्बुजाय भुजङ्गभूषाय पुरान्तकाय नमोस्तु तुभ्यं शरभेश्वराय शमादिषट्काय यमान्तकाय यमादियोगाष्टकसिद्धिदाय उमादिनाथाय पुरातनाय नमोऽस्तु तुभ्यं शरभेश्वराय मृणादिपाशाष्टकवर्जिताय कलिकृतास्मत्पतिपूर्वगाय गुणादिहीनाय गुणत्रयाय नमोऽस्तु कालाय वेदामृतकन्दलाय कल्याणकौतूहलकारणाय स्थूलाय सूक्ष्माय स्वरूपगाय नमोऽस्तु तुभ्यं शरभेश्वराय पञ्चाननाय नीलभास्कराय पञ्चदशार्णद्यपराक्षयाय पञ्चाक्षरेशाय जगद्दिताय नमोऽस्तु तुभ्यं शरभेश्वराय इति श्री शरभेश्वर अष्टकस्तोत्र सम्पूर्णम्